प्रोक्षन् पुरुषं जातमग्रतः भेदगेनायजन्तभाभ्यायश्चये रथो गलिधाभ्यकल्पयन् वन्यमस्याहीत्यं बाहोगतोरोपादनमुच्छेदे ब्राह्मणस्य मुखमासीत् बाहूराजन्यः कृतः होरोततः वैश्यः श्रोत्रोपजायत चन्द्रमामनसो राजश्चक्षोः सूर्यो जायत होत्राद्वाजश्च प्राणश्च मुखादग्निरजायत आभ्यासीदन्तरिक्षमोऽसीर्णाभ्यौः समवर्तत अभ्यां भोमन्दिशस्त्रोत्ताप्तथा लोकान् अकल्पयन् यद्पुरुषेण हविषा देवा यज्ञवदन्वद भवन्तोऽस्यासीदाख्यन्द्रेक्ष्मैर्महासाद्धभिः देहदानं महिमानः सदन्तज प्रपूर्णेहाभ्याः सन्ति देवा।